ॐ श्री गणेशाय नमः। श्री कृष्णाय नमः। श्री कृष्णस्तुतिः। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच कालात्मने नमस्तुभ्य मनादिनिधनाय च अव्यक्ताय नमस्तुभ्यम् अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने विकाराय विकाराय प्रत्यक्षपुरुषाय च गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने अनन्ताय नमस्तुभ्य मच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे हरये सर्वलोकानाम् ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे केशवाय नमस्तुभ्यं पीतवस्त्रधराय च लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम् इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच कालात्मने नमस्तुभ्य मनादिनिधनाय च अव्यक्ताय नमस्तुभ्यम् अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने विकाराय विकाराय प्रत्यक्षपुरुषाय च गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने। अनन्ताय नमस्तुभ्यमच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे हरये सर्वलोकानाम् ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे केशवाय नमस्तुभ्यं पीतवस्त्रधराय च लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम् इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच कालात्मने नमस्तुभ्य मनादिनिधनाय च अव्यक्ताय नमस्तुभ्यम् अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने विकाराय विकाराय प्रत्यक्षपुरुषाय च गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने अनन्ताय नमस्तुभ्यमच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे हरये सर्वलोकानाम् ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे केशवाय नमस्तुभ्यं पीतवस्त्रधराय च। लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच। स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम् इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः। सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः। अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः। कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ। तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच। कालात्मने नमस्तुभ्य मनादिनिधनाय च। अव्यक्ताय नमस्तुभ्यं अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने। विकाराय विकाराय प्रत्यक्षपुरुषाय च। गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने। अनन्ताय नमस्तुभ्य मच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे। नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च। उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे। हरये सर्वलोकानां ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने। शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये। सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे। सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे। केशवाय नमस्तुभ्यं पीतवस्त्रधराय च। लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे। श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच। स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम् इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः। सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः। अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः। कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ। तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच कालात्मने नमस्तुभ्य मनादिनिधनाय च। अव्यक्ताय नमस्तुभ्यम् अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने। विकाराय विकाराय प्रत्यक्षपुरुषाय च। गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने। अनन्ताय नमस्तुभ्यमच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे। नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च। उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे। हरये सर्वलोकानाम् ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने। शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये। सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे। सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे। केशवाय नमस्तुभ्यं पीतवस्त्रधराय च। लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे। श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम्। इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः। सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः। अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः। कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ। तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच कालात्मने नमस्तुभ्य मनादिनिधनाय च। अव्यक्ताय नमस्तुभ्यम् अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने। विकाराय विकाराय प्रत्यक्षपुरुषाय च। गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने। अनन्ताय नमस्तुभ्यमच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे। नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च। उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे हरये सर्वलोकानां ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे। सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे केशवाय नमस्तुभ्यं पीतवस्त्रधराय च। लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच। स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम् इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः। सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः। अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः। कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्। ॐ दृष्ट्वा तस्मिन् जले देवं विस्मयं परमं ययौ। तुष्टावाथ यदुश्रेष्ठो हरिं सर्वगमीश्वरम्। अक्रूर उवाच। कालात्मने नमस्तुभ्य मनादिनिधनाय च। अव्यक्ताय नमस्तुभ्यम् अविकाराय ते नमः। भूतभर्त्रे नमस्तुभ्यं भूतव्याघ्र नमो नमः। नमस्ते सर्वभूतानां नियन्त्रे परमात्मने। विकाराय विकाराय प्रत्यक्षपुरुषाय च। गुणभर्त्रे नमस्तुभ्यं नियमाय नमो नमः। देशकालादिनिर्भेद रहिताय परात्मने। अनन्ताय नमस्तुभ्य मच्युताय नमो नमः। गोविन्दाय नमस्तुभ्यं त्रयीनाथाय सार्ङ्गिणे। नारायणाय विश्वाय वासुदेवाय ते नमः। विष्णवे पुरुरूपाय शाश्वताय नमो नमः। पद्मनेत्राय नित्याय शङ्खचक्रधराय च। उद्यत्कोटिरविप्रख्य भूषणाञ्चितवर्चसे हरये सर्वलोकानां ईश्वराय नमो नमः। सवित्रे सर्वजगतां बीजाय परमात्मने शङ्कर्षणाय कृष्णाय प्रद्युम्नाय नमो नमः। अनिरुद्धाय धात्रे च विधात्रे विश्वयोनये सहस्रमूर्तये तुभ्यं बहुमूर्धाङ्घ्रिबाहवे। सहस्रनाम्ने नित्याय पुरुषाय नमो नमः। नमस्ते नागपर्यङ्क सायिने सौम्यरूपिणे केशवाय नमस्तुभ्यं पीतवस्त्रधराय च। लक्ष्मीघनकुचाश्लेष विमर्दोज्ज्वलवर्चसे। श्रीधराय नमस्तुभ्यं श्रीसायानन्तरूपिणे। ईश्वर उवाच। स्नानकाले पठेद्यस्तु देवं ध्यायन् सनातनम्। इमं स्तवं नरो भक्त्या महद्भिर्मुच्यते ह्यघैः। सर्वतीर्थफलं प्राप्य विष्णुसायुज्यमाप्नुयात्। एवमन्तर्जले देवं स्तुत्वा भागवतोत्तमः। अर्चयामास सजलै कुसुमैश्च सुगन्धिभिः। कृतकृत्यस्तदा क्रूरो निर्गत्य यमुना जलात्।